सेवा श्री गणपतीची ध्यान मंत्र। वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्री गणपती अथर्वशीर्ष शांति मंत्र। ओम भद्रं कर्णेभिः शृणुयाम देवः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरे अंगे तुष्टुवांस धनुभिवेशं देवहितं यदायुः। ओम स्वस्ति न इंद्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांति। मूल मंत्र। ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखलिविद्वं ब्रह्मासि त्वं साक्षादात्मसि नित्यं ऋत्तं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवतोरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवादरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वान्मयत्वं चिन्मयः त्वम् आनन्दमयत्वं ब्रह्ममया त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वस्थिष्ठति सर्वजगदिदं त्वत्तीयलमिष्यति सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिधा नित्यं त्वं ब्रह्मां त्वं विष्णुं त्वं रुद्रं त्वं इन्द्रं त्वं अग्निं त्वं वायुं त्वं सूर्यं त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणं रुध्वम् एतत्त्वमनुस्वरं गकारपूर्वरूपम् अकारो मध्यरूपम् अनुस्वारशान्त्यरूपं बिन्दुरूतरूपं नादः सन्धानं संहिता संधिः शैषा गणेशविद्या गणकऋषिः निच्छ्रूदगायत्री छन्दः गणपतिर्देवता। ओम गणपते नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशं धारिणं रदं च वरदं हस्तर्भिर्बाणं मूषकध्वजनं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तं गन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवजगत्कारणमच्युतम् अविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषपातरम् एवं ध्यायति यो नित्यं स योगी योगिनः वरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः।